श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरसनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अनिरुद्धाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तो भगवत्साक्षाः ये ते बम्बालकाः ये ते शमविरोधेन ब्रह्मकर्मसमारभे एतम् भोः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम आपो ज्योतिरसमृतं ब्रह्मभूर्भुवस्सुरम्। श्री भगवताग्नेय भगवत्रीत्यपुंसवे शोभने द्वितीय मुहूर्ते श्री महाविष्णुराग्नेय वर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चान्द्रमानेन श्रीप्लवनामसंवत्सरे शुभपक्षे शुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषविशिष्टायामस्यां शुभयो यजमानस्य गोत्रस्य नन्दस्य गौतमसुपुत्रस्य गोपालाचार्यनन्दस्य सत्यवतीनन्दस्य यामिनीनन्दस्य धामिनीनन्दस्य सह कुटुम्बानां गौतमसुपुत्रस्य मणिरामाचार्यनन्दस्य लक्ष्मीनरसिंहानन्दस्य सह कुटुम्बानां गौतमसुपुत्रस्य कृष्णमाचार्यनन्दस्य सूर्यमणिनन्दस्य ऐश्वर्यानन्दस्य सह कुटुम्बानां हेमन्तनन्दस्य सह कुटुम्बानां ब्रह्मर्षिपुत्रस्य अमरदीपनन्दस्य कल्याणीनन्दस्य अक्षितलक्ष्मीनन्दस्य ऋतिकानन्द सहकुटुम्बानां सनातनगोत्रस्य अशोकचार्यनन्दस्य लक्ष्मीभाईनन्दस्य सन्तोषकुमारनन्दस्य नवज्योतिनन्दस्य कार्तिकेयानन्दस्य भानुप्रियानन्दस्य स्वातिनन्दस्य सहकुटुम्बानां मुकुनिलगोत्रस्य अशोकयादवनन्दस्य रूपालीनन्दस्य कौशिकनन्दस्य तोरल्यादवनन्दस्य सहकुटुम्बानां सपन्नसगोत्रस्य चंद्रमूर्तिनन्दस्य वैशालीनन्दस्य सहकुटुम्बानां पालपुरगोत्रस्य वेङ्कटरमणारेड्डनन्दस्य श्रीदेवीनन्दस्य साईमनस्विनन्दस्य साईमनोजनन्दस्य सहकुटुम्बानां जलसालगोत्रस्य नारायणानन्दस्य अन्नपूर्णनन्दस्य कृष्णदयनं सहकुटुम्बानां पालपुरगोत्रस्य कृष्णारेड्डिनन्दस्य उमानन्दस्य साईप्रीतमरेड्डनन्दस्य साईप्रीतमरेड्डनन्दस्य सहकुटुम्बानां मेरिकनोलगोत्रस्य शरत्चन्द्रारेड्डिनन्दस्य सुप्रियानन्दस्य भगवान् रेड्डिनन्दस्य शोभानन्दस्य सहकुटुम्बानां कुर्तुनोलगोत्रस्य हर्षवर्धनरेड्डिनन्दस्य मनीषनन्दस्य नरसिंहारेड्डिनन्दस्य इन्दुमतिनन्दस्य सहकुटुम्बानां साङ्केतगोत्रस्य श्रीशैलनन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य अन्वेषानन्दस्य वर्णिकानन्दस्य श्रीनाथनन्दस्य स्रवन्तिनन्दस्य सहस्रानन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहनन्दस्य सोनिनन्दस्य विकासनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां तिरुपनगोत्रस्य महिपालरेड्डनन्दस्य मंजुरानन्दस्य यशवन्तरेड्डिनन्दस्य कवितानन्दस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचरणनन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालाजी वेङ्कटनन्दस्य सहकुटुम्बानां नागर्लगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां अपूर्वशिवगोत्रस्य श्रीकृष्णानन्दस्य हिमजानन्दस्य सहकुटुम्बानां वैद्युतमहार्यगोत्रस्य विजयकुमारनन्दस्य कल्याणीनन्दस्य विष्णुवर्णिकानन्दस्य युवन् सूर्यानन्दस्य सहकुटुम्बानां विपरिचट्लगोत्रस्य विकासानन्दस्य पावनीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानां सहकुटुम्बानां नक्षत्रगोत्रस्य भानुशङ्करनन्दस्य भानुशङ्करनन्दस्य नितनन्दस्य
अनिता नैनंदिस्य रवि आनंद नैनंदिस्य अनीता नैनंदिस्य धर्मब्रह्मण मिगुल पालपुत्रस्य मल्लेश नंदिस्य नागमणि नंदिस्य परमेश्वर नंदिस्य साहित्य नंदिस्य माधव नंदिस्य धर्मब्रह्मण विपल्लभद्रस्य नागवेङ्कटसन्दीप नंदिस्य मौलिका नंदिस्य ज्ञानचैतन्य नंदिस्य वेङ्कटराव नंदिस्य श्यामला नंदिस्य सरगुणमानं शनकरगोत्रस्य नरेश नंदिस्य नागराणी नंदिस्य मनेश्वर नंदिस्य सात्विक नंदिस्य मन्मेक नंदिस्य मनम्मा नंदिस्य सरगुणमानं पैडिपालगोत्रस्य बाबू राव नंदिस्य शिवकुमारी नंदिस्य कृष्णगिरि नंदिस्य विजय कार्तिक नंदिस्य दीप्ति मंदिर नंदिस्य प्रिया नंदिस्य रोहित नंदिस्य राहुलमना मधुमेलवत्रस्य साईनाथ नंदिस्य माधव नंदिस्य सत्यनारायण नंदिस्य रुद्रकला नंदिस्य अरविंद कुमार नंदिस्य सनीता नंदिस्य सरस नंदिस्य लक्ष्मी नंदिस्य सर्वब्रह्माणं ज्ञानपरगोत्रस्य मोहन रेड्डी नंदिस्य वाणी नंदिस्य ऋषिकेश सर्वब्रह्माणं तिरुमलगोत्रस्य वेणुगोपाल रेड्डी नंदिस्य उमादेवी नंदिस्य हर्षवर्धन रेड्डी नंदिस्य हरिवर्धन रेड्डी सर्वब्रह्म लक्ष्मीगोत्रस्य शिवप्रसाद नंदिस्य स्वाति नंदिस्य सौरतेजानं सुब्बाराव नंदिस्य वेंकट रामानंद सर्वब्रह्माणं भारद्वाज गोत्रस्य फणिराम नंदिस्य शेषु नंदिस्य वेंकट श्रीकांत नंदिस्य सर्वब्रह्माणं नरेंद्र गौनंदिस्य नितिन गौनंदिस्य सतीश गौनंदिस्य सुचरिता नंदिस्य आदित्य गौनंदिस्य कृतिका नंदिस्य विनय कुमार गौनंदिस्य अवंतिका सर्वब्रह्मण कौंडिन्य गोत्रस्य श्रीधर गौनंदिस्य राधिका नंदिस्य सौम्या नंदिस्य विजय साई गौनंदिस्य अभियान सर्वब्रह्मण कौंडिन्यगोत्रस्य नागभूषणगौणं स्वरूपिणांदिस्य साहित्यगौणं संगीतं सर्वब्रह्माणं जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनंदिस्य अरुणानंदिस्य फल्गुरिणं सर्वब्रह्माणं रामानुजगोत्रसन्दीपनंदिस्य श्रावण श्रेयांसैलं सर्वब्रह्माणं भास्करब्रह्मर्षगोत्रस्य नागराजनंदिस्य श्रीलतानंदिस्य शिवकुमारनंदिस्य अगन्त्यनं सर्वब्रह्माणं रविप्रगोत्रस्य चन्द्रमौळिनंदिस्य बकुलादेवीनंदिस्य पृथ्वीनंदिस्य पुष्पानंदिस्य निलयनंदिस्य सर्वब्रह्माणं नागस्य गोत्रस्य शनिस्वरूपात्रानंदिस्य प्रवालिनंदिस्य यानं सर्वब्रह्मणं यदुनुबलगोत्रस्य ईश्वररावनंदिस्य सत्यवतीनंदिस्य लोकेशनंदिस्य नंदितानंदिस्य गुरुचरणनंदिस्य मिहिरानंदिस्य किशोरनंदिस्य श्रीलतानंदिस्य निखिलानंदिस्य निकितानंदिस्य गान्धीनंदिस्य नीतनंदिस्य सर्वब्रह्मणं माद्रस्य गोत्रस्य सूर्यनारायणमूर्तिनंदिस्य करुणाशनं सर्वब्रह्माणं कौंडिन्यगोत्रस्य कनकराजनंदिस्य सीतानंदिस्य ऋत्विकं सायरक्षितानं सर्वब्रह्माणं उकुनीलगोत्रस्य शिवशंकररेड्डिनंदिस्य दोष्टानंदिस्य साईष्कानंदिस्य विनोनं सर्वब्रह्माणं जलकरगोत्रस्य पवनकुमारनंदिस्य पद्मावती किरणमीनं सन्मनं सर्वब्रह्माणं वसिष्ठमहाराजगोत्रस्य किरण कुमार नंदिस्य प्रियंका नंदिस्य इक्षिता नंदिस्य जयरामन सर्वब्रह्म दक्षिण महामंगोत्रस्य शंकर नंदिस्य लक्ष्मी देवी नंदिस्य मनोहर नंदिस्य भानुतेजा नंदिस्य मिहिरा नंदिस्य गौतम सर्वब्रह्मण मार्कंडेय गोत्रस्य अच्युताराव नंदिस्य सुवर्णा नंदिस्य संहिता नंदिस्य चरितानं सर्वब्रह्मणं वार्धुलस्य गोत्रस्य सामशिवदेवनंदिस्य जगदानंदिस्य श्राव्यानंदिस्य श्रुतिनंदिस्य प्रभादेवनं सर्वब्रह्मणं वसिष्ठमहाराजगोत्रस्य साईज्ञेशनंदिस्य श्रावणं श्रीहानं सर्वब्रह्मणं मार्कण्डेयगोत्रस्य राममोहन दावनंदिस्य रेणुकानं साईपेशनं प्रीतिनं सर्वब्रह्मणं चंद्रबलगोत्रस्य संतोष कुमारांदिस्य रजतनंदिस्य वेंकटम्मानं सर्वब्रह्मणं गौतमगोत्रस्य पट्टाभिरामाचरणंदिस्य माधवनं सर्वब्रह्मणं भार्गवस्य गोत्रस्य रविचन्द्रानंदिस्य राम अनिलानंदिस्य सर्वब्रह्मणं
आत्रेयसपत्रस्य एयं वञ्चनन्यस्य लक्ष्मीदिव्यानन्दस्य लक्ष्मीप्रख्यातकुटुम्बानं निगुरोपत्रस्य रमेन्द्रनाथरेड्डन्यस्य सुभाश्रीनन्यस्य निहारिकारेड्डन्यस्य कार्तिकारेड्डन्यस्य रामसुब्बारेड्डन्यस्य नागलक्ष्मणकुटुम्बानं अभिषेकं सहकुटुम्बानं कश्मीरशोधस्य प्रवीण कुमार रामदेश अम्मानामदेश रत्यग्नं मानसेनं सहकुटुम्बानं वच्चंबेडपत्र सरोजिबाईरामदेश भाग्यानामदेश श्रीनिवासनं कवितानं सिद्धार्थनं सहस्रणं सहकुटुम्बानं सोमराजपत्रस्य इंदिराबाईरामदेश मोहन शिवकुमार रामदेश श्रुतिनामदेश अभिषेकनामदेश सहकुटुम्बानं बलिपत्रस्य राजेंद्र रामदेश निर्मलं नितीशं रणेशं सहकुटुम्बानं अभिषेकनामदेश रेणुकानामदेश अलित्रीनामदेश रेयांशं सहकुटुम्बानं भारद्वाजपत्रस्य सत्यशनामदेश अमानंत विनायकं सहकुटुम्बानं मार्कण्डेयपत्रस्य श्रीकान्तनामदेश महेश्वरनामदेश अक्षित्रां सहकुटुम्बानं सहकुटुम्बानं सोलपत्रस्य विश्वनाथ प्रताप यादवनामदेश सुधनानामदेश श्रेयांश यादवनामदेश नितीश यादवं सहकुटुम्बानं पद्मनिपत्रस्य अशोक कुमारं शारदानं हरीशानंदस्य विक्टोरियानं दियानं सिद्धानं सहकुटुम्बानं पांडवपत्रस्य बालकृष्णानंदस्य मंजुलानंदस्य निरजनं श्रेयस्करं मेयसनं देवांशं सहकुटुम्बानं वडकरशपत्रस्य सत्यवतीदेवीनंदस्य वनिकुमारनंदस्य श्रीगौरीनंदस्य निष्कानंदस्य अर्जुननंदस्य पादसरनम्यस्वामी श्रीरामनं सहकुटुम्बं जोगर्लपत्रस्य दयानंद यादवनंदस्य वरलक्ष्मीनंदस्य बालेशनंदनंदस्य नागराज यादवं सहकुटुम्बानं कुलमालपत्रस्य रोशननंदस्य इंदुनंदस्य अक्षितानं प्रतिष्ठानं सहकुटुम्बानं कन्नूरपत्रस्य साईकिरणनंदस्य प्रतिभानं षण्मुखानन्दनं सहकुटुम्बानं पूतलपत्रस्य रणसिंहानंदस्य विजयलक्ष्मणस्य चन्द्रशेखरनंदस्य लतानं सहकुटुम्बानं पूतलपत्रस्य गीतश्रीनामदेश राजूनामदेश चंद्रहासनामदेश पन्नागरामदेश सहकुटुम्बानं भारद्वाजपत्रस्य रतन बालराजनामदेश संध्याराणीनामदेश ऐश्वर्यानामदेश हर्षितानामदेश कार्तिकेयराजनं सहकुटुम्बानं जमदग्निपत्रस्य शंकररावनामदेश शोभाराणीनामदेश शिवकुमारनामदेश राधिकानामदेश गायत्रीनामदेश महेशनामदेश श्रियानामदेश सहकुटुम्बानं कौंडिन्यपत्रस्य जयरामगौडनंदस्य राणीनंदस्य अरुणकुमारनंदस्य निकितानंदस्य हर्षवर्धनं सहकुटुम्बानं चंद्रपालपत्रस्य हरिप्रसादरेड्डिनंदस्य ज्योतिनंदस्य जितेन्द्रप्रसादरेड्डिनंदस्य विनीतप्रसादरेड्डिनं सहकुटुम्बानं परशुरामपत्रस्य जयकुमारनंदस्य लतादेवीनंदस्य आरुद्रनंदस्य आर्यनं सहकुटुम्बानं कौंडिन्यपत्रस्य वासुगौनंदस्य काव्यनंदस्य प्रणवीनंदस्य यशस्विनं सहकुटुम्बानं वानप्रपत्रस्य हनुमन्तरानंदस्य लक्ष्मीनंदस्य पार्थानंदस्य स्वातिनंदस्य रुक्मिणीनंदस्य आदित्यनं सहकुटुम्बानं सनातनपत्रस्य रघुचारिनंदस्य लावण्यनंदस्य दीपकनंदस्य पवननंदस्य छद्मचारिनंदस्य सहकुटुम्बानं जनार्दनपत्रस्य लोकश्रीनंदस्य अरुणनंदस्य वन्दनानंदस्य जयम्मानं सहकुटुम्बानं पडुनलपत्रस्य कोटेश्वररावनंदस्य शेषकुमारीनंदस्य वेङ्कटसाईनंदस्य अर्चितानं सहकुटुम्बानं गार्गीगोत्रस्य संध्याराणीनंदस्य रविनंदस्य भास्करनं सहकुटुम्बानं पारखेगोत्रस्य सोमयनंदस्य रूपादेवीनंदस्य शरण्यनंदस्य लितीशनंदस्य लिनीशनंदस्य सहकुटुम्बानं शिवभद्रस्य साईकिरणनंदस्य हेमलतानंदस्य शैलजानंदस्य पद्मानं सहकुटुम्बानं
गुरुपालवतस्य सुधाकररेड्डन्यस्य सर्वजनन्यस्य वंशीकृष्णान्यस्य हरिदेव्यानां स्वरादेव्यर्थमयूखनं ब्रह्मणं टम्बुटोरिपत्रस्य वरुणकुमाररेड्डन् दुष्पनं तन्मिहानं च मदन्मोहनरेड्डन्यस्य भूलक्ष्मीदेवनं सहब्रह्मणं कोणिनिपत्रस्य जनचक्रमोहनन्यस्य राजेश्वरीनन्यस्य हर्षवर्धनवर्णं सहब्रह्मजनार्दनपत्रस्य सिद्धार्थनन्यस्य प्रियदर्शनन्यस्य शोभा राणीनन्यस्य सहब्रह्मणं मोदनपत्रस्य रामभूपालरेड्डन्यस्य श्रावणीनन्यस्य गोवर्धनरेड्डन्यस्य विजयलक्ष्मणन्यस्य सहब्रह्मणं मार्कण्डेयगोत्रस्य वेणुगोपालनन्यस्य वाणीश्रीनन्यस्य विजयतनन्यस्य प्रत्युषनं सहब्रह्मणं कमनौलगोत्रस्य चित्ररेड्डन्यस्य पद्मनाभस्य राजेशरेड्डन्यस्य नम्रतनं सहब्रह्मणं वेदबालगोत्रस्य रविशङ्करनन्दस्य रजनीनन्दस्य महेश्वरनन्दस्य विजयलक्ष्मणं सहब्रह्मणं वशिष्ठगोत्रस्य वेदाधरवीन्द्रनन्दस्य निर्मलानन्दस्य विजयलक्ष्मणं सहब्रह्मणं भारद्वाजगोत्रस्य मधुरानन्दस्य निखिलानन्दं सहब्रह्मणं काश्यपगोत्रस्य रमादेवीनन्दस्य मनोजनं सूर्यरणं सहब्रह्मणं कौंडिन्यगोत्रस्य श्रीहरिहर भास्कर पनामला शर्मानन्दस्य मीनाक्षीदेवीनन्दस्य तेजस्विनं सहब्रह्मणं टङ्गुटोलगोत्रस्य सन्तोषरेड्डिनन्दस्य उषाश्रीनन्दस्य हंसनेरेड्डिनन्दस्य दशरथरेड्डन् सहब्रह्मणं कौंडिन्यगोत्रस्य वासुदेवनन्दस्य साहित्यतिनन्दस्य दीपनन्दस्य दक्षितनन्दस्य सावित्रीनन्दस्य सहब्रह्मणं मुनुगोलगोत्रस्य वीरप्रवीणरेड्डिनन्दस्य चैतन्यानन्दस्य आरक्षनिर्वाणं सहब्रह्मणं शिवगोत्रस्य कुमारं स्टेलानं सूर्यकुमारनन्दस्य कार्तिकेयनं सहब्रह्मणं नागेन्द्रमहाशिवगोत्रस्य नदीकुमारनन्दस्य मनीषानन्दस्य रेणुकानन्दस्य धीरनन्दस्य ध्रुवनन्दस्य गौतमकुमारं सहब्रह्मणं गौतमगोत्रस्य फणिकुमारनन्दस्य सौजन्यनन्दस्य वेङ्कटनागरदेशं सहब्रह्मणं सूर्यकुलगोत्रस्य राजेन्द्रकान्त सुरेखानं शिवरामकृष्णप्रसन्नन्दस्य बालाजीप्रसन्नन्दस्य कलावचनं सहकुटुम्बानं नरेन्द्रगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनन्दस्य वाणीनन्दस्य सृजनवर्मनन्दस्य लक्ष्मीश्रुतिनन्दस्य यानं ऋषिनं सहकुटुम्बानं मनुष्यगोत्रस्य वेङ्कटस्वामराजनन्दस्य शिल्पानन्द दियानं सज्जनं सहकुटुम्बानं श्रीवत्सगोत्रस्य जगन्मोहनरावनन्दस्य भावनानं साईमानसनन्दस्य भारतीनं सहकुटुम्बानं राजनालगोत्रस्य श्रीकल्याणनन्दस्य सुधाराणीनन्दस्य श्रीवैष्णवीनन्दस्य सहकुटुम्बानं रेणुवल्लभोत्रस्य अश्विनरेड्डिनन्दस्य पावनीनन्दस्य टीनारेड्डनन्दस्य रियाजरेड्डन् सहकुटुम्बानं वेदलगोत्रस्य राकेशनन्दस्य सहकुटुम्बानं कोणालगोत्रस्य दुर्गाप्रसादनन्दस्य सुब्बलक्ष्मीनन्दस्य यशवन्तवेङ्कटसाईकुमारनन्दस्य चामिका गौरीप्रियानं सहब्रह्मणं सुवर्णगोत्रस्य अग्निमित्रानन्दस्य श्रुतिनन्दस्य आरोष्टानन्दस्य ज्ञानेश्वर रत्नमाननं सहकुटुम्बानं बलिगोत्रस्य अरुणकुमारनन्दस्य बबीतानन्दस्य गुणाद्यानन्दस्य गुणवर्धनं सहकुटुम्बानं परिगोत्रस्य अनिलकुमारनन्दस्य सत्यस्वप्नानन्दस्य सुधीक्षानन्दस्य सुवंशिवनं चन्द्रकलानं सहब्रह्मणं शरगोलगोत्रस्य मोहनरेड्डिनन्दस्य सुचितानन्दस्य श्रीलवणीन्द्रनन्दस्य श्रीलक्षणानन्दस्य राजारेड्डिनं सहब्रह्मणं कमण्डलगोत्रस्य रङ्गयगौडनन्दस्य मङ्गमानं साईरामगौडनं तुलसीनं सहब्रह्मणं चिन्तलगोत्रस्य वेङ्कटगुरुचरणं कार्तिकनन्दस्य मधुरिमानन्दस्य महालक्ष्मी सायुधृतिनन्दस्य श्रीनिवासरावनन्दस्य सत्यवचनं सहकुटुम्बानं प्रवीणगोत्रस्य राजीयानन्दस्य अन्युमनन्दस्य कृष्णानन्दस्य सहकुटुम्बानं
गंगावरणस्य श्रीकान्तान्यस्य वर्णेन ज्योत्सनं सहकुटुम्बानां पचिकामगोत्रस्य राधाकृष्णनाम्यस्य ममतानां दीपक्नाम्यस्य वैशालीनाम्यस्य वेङ्कटरामनाम्यस्य लीलानां सहकुटुम्बानां मधुरेडिगोत्रस्य श्रीकान्तनाम्यस्य ममतानाम्यस्य श्रेयानाम्यस्य मुकुन्दमनुराधानां सहकुटुम्बानां कौण्डिन्यसवर्गस्य श्रीनिवासराजनाम्यस्य कृष्णकुमारनाम्यस्य ऋषिकेशान्यस्य श्रीलक्ष्मीनाम्यस्य नवीनाम्यस्य अभिज्ञानं सहकुटुम्बानां वैशल्यगोत्रस्य चन्द्रशेखररेड्डाम्यस्य माधुरीनाम्यस्य साई कृष्णारेड्डाम्यस्य वज्रमानं सहकुटुम्बानां पालतीगलगोत्रस्य पुल्लय्यनाम्यस्य हेमलतानाम्यस्य सिद्धार्थ साईचन्द्रनाम्यस्य भार्गवीनाम्यस्य चारुहासिनाम्यस्य सूर्यवेदानं सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडाम्यस्य रजतानाम्यस्य हर्षवर्धनाम्यस्य परिणयनं सहकुटुम्बानां नीलचन्द्रगोत्रस्य प्रभाकररेड्डाम्यस्य वाणिश्यनाम्यस्य नागेश्वरेणाम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरसिंहनाम्यस्य सुमित्रनाम्यस्य लक्ष्मीपतिनाम्यस्य गीतानाम्यस्य वेदनाम्यस्य आराध्यानं सहकुटुम्बानां श्रीवल्लभद्रस्य दोड्ल वेंकटेश पांडुनाम्यस्य वेंकटरत्नं नाम्यस्य रमेशनाम्यस्य सहकुटुम्बानां सनातनगोत्रस्य श्रीनिवासनाम्यस्य पूर्णिमानाम्यस्य राहुलनाम्यस्य रम्यश्रीणं भरचन्द्रगोत्रस्य वेंकटेश्वरनाम्यस्य लक्ष्मीनाम्यस्य वेंकटसाई चैतन्यनां सहकुटुम्बानां मदाकरगोत्रस्य विजयकुमारनाम्यस्य नागलक्ष्मणं सन्तोषकुमारनाम्यस्य अनुषानाम्यस्य सान्वीनाम्यस्य श्रेयानाम्यस्य साईकिरणनाम्यस्य राजेश्वरनं सहकुटुम्बानां मुण्डकरगोत्रस्य नागराजनाम्यस्य कृष्णवेणीनाम्यस्य विनीतनाम्यस्य अक्षतानाम्यस्य रघुरामानं सहकुटुम्बानां गिरिराजगोत्रस्य श्रीनिवासरावनाम्यस्य धनलक्ष्मणाम्यस्य आदित्यनाम्यस्य पारदसारथनाम्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य सुनीलनाम्यस्य श्रीकलानाम्यस्य धीरजनाम्यस्य सञ्जनानां सहकुटुम्बानां प्रज्ञारजगोत्रस्य विजयगोपालनाम्यस्य लक्ष्मीकुमारनाम्यस्य शरत्चन्द्रनाम्यस्य लास्यनाम्यस्य सिद्धार्थजयचन्द्रनां सहकुटुम्बानां सुधीष्णसौर्यगोत्रस्य नागभूषणस्य ललितानाम्यस्य वीरेन्द्रनाम्यस्य समक्षनाम्यस्य अशिन्द्राम्यस्य अनीशाम्यस्य आद्यानां दयाक्षं सहकुटुम्बानां वेगगोत्रस्य कुमारबाबुनाम्यस्य प्रशान्तिनाम्यस्य यजुर्वेदकुमारनाम्यस्य वेङ्कटरमणनाम्यस्य आनन्दमानं सहकुटुम्बानां संगमगोत्रस्य मधुसूदनरावनाम्यस्य पद्मावतीनाम्यस्य हरिप्रसादनाम्यस्य मञ्जुलानाम्यस्य गगनानाम्यस्य चन्द्रप्रकाशं ज्योतिर्मयां देवीशनं सहकुटुम्बानां बैडिपालगोत्रस्य अमरेन्द्ररेड्डिनाम्यस्य लिङ्गारेड्डिनाम्यस्य वसुमतीनाम्यस्य विजयभास्कररेड्डिनाम्यस्य हरिप्रियानाम्यस्य तन्वीरेड्डिनाम्यस्य मन्वीरेड्डिनं सहकुटुम्बानां हिंसल्यगोत्रस्य किरणकुमारनाम्यस्य माधवेनाम्यस्य चिन्मयायतं लिङ्गनं सुभद्रणं सहकुटुम्बानां भागधरगोत्रस्य लिङ्गं नाम्यस्य लावण्यनं सञ्जनं च मणिहासनं सहकुटुम्बानां चण्डीश्वरगोत्रस्य विवेकानन्दनाम्यस्य लीलावतनाम्यस्य विक्रान्तनाम्यस्य पद्मिनीनाम्यस्य मनस्विनाम्यस्य हर्षिनं सहकुटुम्बानां वेणुगोत्रस्य माधवनं सहकुटुम्बानां तलाटिगोत्रस्य शेखरराम सराडितनं दीक्षानं सहकुटुम्बानां कपिलमांशगोत्रस्य राजेश्वररामस्य पुष्पानाम्यस्य अभिषेकं श्रुतिप्रियं सहकुटुम्बानां आत्रेयशगोत्रस्य वेङ्कटगोपालकृष्णमूर्तिवर्णाकृष्णरामस्य वेङ्कटसूर्य अच्युतरामसुब्बरामस्य लीला हरिप्रियानं सहकुटुम्बानां मार्कण्डगोत्रस्य श्रीनिवासनाम्यस्य माराधनं लक्ष्मीकान्तं सहकुटुम्बानां अशुभनीलगोत्रस्य साईनाथनाम्यस्य माधवनं सहकुटुम्बानां कलांशगोत्रस्य धर्मेन्द्रनाम्यस्य शोभानाम्यस्य अशुद्राम्यस्य राधिकानं सहकुटुम्बानां मार्कण्डगोत्रस्य श्रीनिवासाम्यस्य माराधनं लक्ष्मीकान्तं नीतिकानं सहकुटुम्बानां बैडिपालगोत्रस्य वरसाईकृष्णनाम्यस्य वेङ्कटरमणनाम्यस्य दुर्गालक्ष्मीनाम्यस्य मणिकण्ठानाम्यस्य नागलक्ष्मणं सहकुटुम्बानां भार्गवराजगोत्रस्य वंशीकृष्णानाम्यस्य ललितानं सहकुटुम्बानां काशीपतिगोत्रस्य पट्टाभिरामनाम्यस्य बालसरस्वतीनाम्यस्य रविकुमारनाम्यस्य लक्ष्मीनाम्यस्य आदित्यरामनाम्यस्य सहकुटुम्बानां रेचल्यगोत्रस्य नरसय्यनाम्यस्य ललितानाम्यस्य वरकुमारधरनाम्यस्य वन्दनानं सहकुटुम्बानां अक्षत्रगोत्रस्य सुब्रह्मण्यनाम्यस्य पल्लवीनाम्यस्य नव्यश्रीनाम्यस्य साईचरणनाम्यस्य सहकुटुम्बानां हिनापलगोत्रस्य श्रीनिवासनाम्यस्य दिव्यानन्द वरदेनं सहकुटुम्बानां चण्डेश्वरगोत्रस्य अशोकनाम्यस्य प्रेमालतानाम्यस्य राजनाम्यस्य राकेशस्य
निर्मला कुमारं दिवाकरं अनितानं सहकुटुं बसवेश्वरगोत्रस्य रमेश कुमाररामस्य विनावरगोत्रस्य श्रीनिवासं दिव्यानन्दं वन्देनं सहकुटुं चण्डीश्वरगोत्रस्य अशोकनामस्य प्रेमलतानामस्य राहुलनामस्य राकेशं सहकुटुं श्यामरावनामस्य निर्मला कुमारं दिवाकरनामस्य अनितानं सहकुटुंबानां बसवेश्वरगोत्रस्य रमेश कुमारं चवर्धनस्य कार्तिकं सहकुटुंबानां चम्मदरगोत्रस्य कृष्णेनस्य निर्मलनस्य शिवानन्दं सहकुटुंबं तात्रेयगोत्रस्य आदित्यानस्य निहारिकानस्य सहकुटुंबं जयगोत्रगोत्रस्य श्रीधररेड्डनस्य प्रसन्नलक्ष्मणस्य संतोष रेड्डीनस्य अशस्त्रीनस्य जयश्रेड्डनस्य सहकुटुंबानां सोरलगोत्रस्य महेंद्र यादव नंदस्य उमाराणी नंदस्य स्नेहा नंदस्य साई शरण नंदस्य मनोज नंदस्य मल्लिकार्जुन नंदस्य वदनानंद सहकुटुंबानां कौशिकगोत्रस्य लोककुमारं संगीतकुमारी नंदस्य हिमानी नंदस्य प्रियांशनं सहकुटुंबानां श्रीवत्सगोत्रस्य सूर्यकुमार नंदस्य उषा नंदस्य महाजनं संदीपनं सहकुटुंबानां सनातनगोत्रस्य बालयानंद जनाबाबु नंदस्य आनंद नंदस्य सौजन्य नंदस्य तनु श्रीलक्ष्मी नंदस्य नवनिका श्रीलक्ष्मी सहकुटुंबानां वेदरसगोत्रस्य रामकृष्ण नंदस्य रामकृष्णनन्दस्य सीतालक्ष्मीनन्दस्य श्रीलक्ष्मीनन्दस्य अन्नपूर्णानन्दस्य सहकुटुंबानां आर्यगोपालगोत्रस्य वेङ्कटस्वामिनन्दस्य पद्मावतीनन्दस्य नित्यश्रीनन्दस्य आदित्यनसंयमनयङ्गपरं सहकुटुंबानां अनन्तरशिवगोत्रस्य रतननन्दस्य राजेश्वरन सहकुटुंबानां अक्षिन्द्रगोत्रस्य नरसिंहरावनन्दस्य स्वप्नानन्दस्य लक्ष्मीकान्तनन्दस्य हेमन्तनन्दस्य लक्ष्मीनन्दस्य ऐश्वर्यनं सहकुटुंबानां सनातनगोत्रस्य बालयं जनाबाबुनन्दस्य आनन्दनन्दस्य सौजन्यनं तन्नश्रेणं नवनिकटनं सहकुटुंबं मेडिदेवगोत्रस्य वेङ्कटरेड्डनन्दस्य श्रीदेवनन्दस्य मन्वितनं सहकुटुंबानां श्रीशैलगोत्रस्य राघवेश्वररावनन्दस्य रमादेवीनन्दस्य रविकृष्णनन्दस्य जयादेवनं धन्विनागस्य ऐश्वर्यनं सहकुटुंबं नुटिचक्रगोत्रस्य वेणुमाधवनन्दस्य मोहिनी शान्तिनन्दस्य नित्यसायिष्णं जयत्रसायिष्णं अन्तर्गतस्य श्रीनिवासनन्दस्य मञ्जुनन्दस्य साईकृष्णं वेङ्कटनं सहकुटुंबानां हर्षवर्धनस्य निखिलं सतीशनं सहकुटुंबानां बालप्रबोधस्य महेन्द्ररेड्डनन्दस्य गीतानन्दस्य ऋतिकरेड्डनं सहकुटुंबानां चण्डोज्योतिरस्य रविनन्दस्य राधिकानन्दस्य अविनाशनन्दस्य वीरास्वामिनन्दस्य लक्ष्मणं सहकुटुंबानां शिवगोत्रस्य शङ्करराजनन्दस्य शैलजानन्दस्य ओंकारनं शिवानन्दं सहकुटुंबं मुनिकरगोत्रस्य वेंकटनारायणं श्रीधर सावित्रीनन्दस्य इतरा श्रीनिवासनन्दस्य मोहिनीनं सहकुटुंबानां बैडिपालगोत्रस्य कोटवीर वेङ्कटसत्यनारायणनन्दस्य श्रीलक्ष्मीनन्दस्य साईदुर्गादशनन्दस्य वेङ्कटजयनं सहकुटुंबं नागेश्वरगोत्रस्य श्रीनिवासनन्दस्य स्वाति राणीनन्दस्य इशिकानन्दस्य इशिकानं सहकुटुंबं अत्यकर्मणगोत्रस्य भानुप्रकाशनस्य नागरिकानन्दस्य योगानन्दस्य पाण्डुनन्दस्य भाग्यमानं सहकुटुंबं नक्षत्रगोत्रस्य ऋषभजनन्दस्य सत्यमानस्य श्यामकुमारनं साईकुमारनं स्वातिनन्दस्य सहकुटुंबं गार्गीगोत्रस्य श्रीनिवासनन्दस्य वसन्तानन्दस्य निकेतनन्दस्य नित्यनन्दस्य सहकुटुंबानां अनाभरणगोत्रस्य साईलुनन्दस्य लक्ष्मीनन्दस्य हेमन्तप्रसादनन्दस्य नन्दिनं साईगिरिधरस्य संकेतनं सहकुटुंबानां औन्नन्यगोत्रस्य पारिजातनन्दस्य वेङ्कटेशनन्दस्य मञ्जुनानं लक्ष्मीप्रसन्नं सहकुटुंबानां पशुकुलगोत्रस्य स्वप्नानन्दस्य नागचन्द्रनन्दस्य नितिनन्दस्य सहकुटुंबानां
भगवताग्नीया भगवद्प्रीत्यर्थं व्यासन्यासे देवी कोटिदेवता पूजां च करिष्येवं ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्ते श्रीमात्रे नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थम् अक्षतां समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनं समर्पयामि शुद्धोदकस्नानं वस्त्रार्थं पुष्पाणि समर्पयामि श्रीमात्रे नमः। यज्ञोपवीतार्थं मत्स्यदानं समर्पयामि अलङ्करणार्थं पुष्पाणि समर्पयामि श्रीमात्रे नमः। नानाविध परिमलपत्रपुष्प पूजा करिष्यामि। ओम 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 प्रकृत्यै नमः विकृत्यै नमः विद्याय नमः श्रद्धाय नमः भगवत्यै नमः श्रद्धे नमः परमात्मिकाय नमः वाचे नमः पद्मार्याय नमः पद्माय नमः सुजये नमः स्वाहाय नमः स्वधाय नमः सुधाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्मे नमः नित्यपुष्टाय नमः शिवावर्ये नमः आदित्ये नमः दित्ये नमः दीप्त्याय नमः वसुधाय नमः वसुधान्ये नमः कमलाय नमः कान्ताय नमः कामाक्षे नमः क्रोधसम्भवाय नमः अनुग्रहप्रदाय नमः बुद्धये नमः अनघाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्त्याय नमः पुष्टये नमः दारिद्र्यनाशिन्ये नमः नीतिवस्करण्ये नमः शान्ताय नमः शुक्लवाल्याम्बराय नमः धिये नमः भास्कर्ये नमः विष्णुनिलयाय नमः परारोहाय नमः अश्विन्ये नमः वसुन्धराय नमः उदाराङ्गाय नमः हरिण्ये नमः हेमवालिन्ये नमः अनधान्यवर्त्ये नमः दये नमः इदसौम्याय नमः ध्रुववेश्वरानन्दाय नमः वरलक्ष्मे नमः वसुप्रदाय नमः हिरण्यप्राकाराय नमः समुद्रतनयाय नमः प्रियाय नमः मङ्गलादेव्यै नमः विष्णुवक्षस्थलस्थिताय नमः नारायणसमाश्रिताय नमः दारिद्र्यसंधिन्ये नमः सर्वोपद्रवारिण्ये नमः दुर्गाय नमः महाकाल्ये नमः ब्रह्मविष्णुशिवात्मकाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्ये नमः श्रीमात्रे नमः नानाविधपत्रं पूजां समर्पयामि धूपम् साक्षात् दीपदर्शय नैवेद्यं मुहूर्भवत्वः अर्थवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अथवैशल्यं शुद्धात्म्यं समर्पयामि ताम्बूलानं ताम्बूलमर्पयामि कर्पूरनीराजनम् ओम सम्राट नीराजनं दर्शयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि मंत्रपुष्पं राजाधिराजाय वाहिने नमो वयं वै श्रवणाय कुर्महे समें कामां कामकामाय यमश्चं कामेश्वरो वै श्रवणो ददातुः कुबेराय वै श्रवणाय महाराजाय नमः। ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिः त्वं यज्ञस्त्वं भजत्कारस्तमन्तस्त्वं रुद्रस्त्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिः पञ्चताप आपो ज्योतिरसमिदं ब्रह्मोर्भवस्वरं
गीता सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्माणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवों वेदोक्तसवर्णदिव्य मन्त्रपुष्पं समर्पयामि प्रदक्षिणं यानि गाञ्जपापानि जन्मान्तर्कृतानि च तानि तानि प्रदक्षन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भव त्राहि मा कृपया देवा शरणागतवत्सल अन्यदाञ्जनन्नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष श्रिया वै देवता प्रदक्षिण नमस्कार नमस्कार पराग नमस्कार पूजां समर्पयामि मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी यत्पूजितं मया देवी परिपूर्णं तस्मिन् याद्यावाहनादि षोडशोपचारपूजां समर्पयामि।